नवग्रहस्तोत्रम् श्रीसूर्यस्तुतिः जपाकुसुमसङ्कासं कास्यपेयं महाद्युतिं तमोरिं सर्वपापद्धं प्रणतोऽस्मि दिवाकरं श्रीचन्द्रस्तुतिः तदिसङ्गतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं श्री अंगारकस्तुतिः तरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् बुधस्तुतिः प्रियङ्कुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् गुरुस्तुतिः देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं भुक्तिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं श्रीशुक्रस्तुतिः हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् शनिस्तुतिः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरं श्रीराहुस्तुतिः अर्थकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहगर्भसम्भूतं तं राहुं प्रणमाम्यहम् श्रीकेतुस्तुतिः पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्